श्रीगुरुभ्यो नमः। हरिः ओम्। इयं वैरजता असौ हरिणी यद्रुक्मो भवतः आभ्यामेवैनमुभयतः परिगृह्णाति वरुणस्य वा अभिषिच्यमानस्यापः इन्द्रियं वीर्यन्निरघ्नन् तत्सुवर्णगुं हिरण्यमभवत यद्रुक्ममन्तर्दधाति इन्द्रियस्य वीर्यस्यानिर्घाताय शतमानो भवति शतक्षरः शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति आयुर्वै हिरण्यम् आयुष्या एवैनमभ्यतिक्षरन्ति तेजो वै हिरण्यम् तेजस्या एवैनमभ्यतिक्षरन्ति वर्चो वै हिरण्यम् वर्चस्या एवैनमभ्यतिक्षरन्ति। हरिः ओम्। ವೇದಘೋಷವನ್ನು ನೆರವೇರಿಸಿಕೊಟ್ಟಂತಹ ಪದ್ಮಪುಷ್ಪ ಗುರುಕುಲದ ಶಿಷ್ಯರಿಗೆ ಪರಮಪೂಜ್ಯರ ಆಶೀರ್ವಾದವನ್ನು ಕೋರಿ ದೇವನೆಲ್ಲಿಹನೆಂದು ಯಾರು ಹೇಳಲು ಬಲ್ಲ.